लोकैकदीपाङ्कुरान्मन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरा त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रिया लक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा भाषमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तुते विद्महे विष्णुपत्न्यै च धीमहि लक्ष्मी प्रचोदयात् वामं वाममद्य सवितः सवितरद्य वामं वाममद्य सवितः सवितरद्याद्य सवितर्वामं वामगो सवितरद्याद्य सवितर्वामं सवितर्वामं वामगो सवितः सवितर्वाममुगो वामगो सवितः सवितर्वाममो वाममुगो वामं वाममुष्वश्व उवामं वाममुष्वः उभुष्व दिवे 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 दिवेश्व उभुष्व दिवे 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 दिवेश्वश्व दिवे दिवे वामं वामं दिवे दिवेश्वश्व दिवे दिवे वामं दिवे दिवे वामं वामं दिवे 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 वाममस्मभ्यमस्मभ्यं वामं दिवे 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 वाममस्मभ्यम् दिवे दिव इति दिवे दिवे वाममस्मभ्यमस्मभ्यं वामं वाममस्मभ्यगुं सावीरस्मभ्यं वामं वाममस्मभ्यगुं अस्मभ्यगुं सावीरस्मभ्यमस्मभ्यगुं अस्मभ्यमित्यस्माभ्यम् सावीरिति सावी वामस्य वामस्य हि क्षयस्य हि वामस्य वामस्य हि क्षयस्य क्षयस्य हि क्षयस्य देव देव क्षयस्य हि क्षयस्य देव क्षयस्य क्षयस्य देव भूरेर्भूरेर्देव क्षयस्य क्षयस्य देव भूरे देव भूरेर्भूरेर्देव देव भूरेरया भूरेर्देव देव भूरेरया भूरेर्भूरेरया धिया धिया भूरेर्भूरेरया धिया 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 वामभाजो धिया धिया वामभाजः वामभाजो धिया धिया वामभाजस्याम वामभाजो धिया धिया वामभाजस्याम वामभाजो वामभाजस्याम वामभाज इति वामभाजः यामेति स्याम नुकं विष्णोर्विष्णोर्नुकं वीर्याणि नुकं विष्णोर्विष्णोर्नुकं वीर्याणि नुकं वीर्याणि प्रप्रवीर्याणि नुकं वीर्याणि प्रप्रवीर्याणि वीर्याणि प्रवोचं प्रवीर्याणि वीर्याणि प्रवोचं
प्रप्रवोचय्यो यो वोचं प्रप्रवोचय्यः वोचय्यो यो वोचं वोचय्यः पार्थिवानि पार्थिवानि यो वोचं वोचय्यः पार्थिवानि यः पार्थिवानि पार्थिवानि यो यः पार्थिवानि विममे विममे पार्थिवानि यो यः पार्थिवानि विममे पार्थिवानि विममे विममे पार्थिवानि पार्थिवानि विममे रजागुंसि रजागुंसि विममे पार्थिवानि पार्थिवानि विममे रजागुंसि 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 विममे विममे रजागुंसि यो यो रजागुंसि विममे विममे रजागुंसि यः मम इति विममे रजागुंसि यो यो रजागुंसि रजागुंसि यो अस्कभायदस्कभायद्यो रजागुंसि रजागुंसि यो अस्कभायद यो अस्कभायदस्कभायद्यो यो अस्कभायदुत्तरमुत्तरमस्कभायद्यो यो अस्कभायदुत्तरमुत्तरमस्कभायदस्कभायदुत्तरगो सधस्थगो सधस्थमुत्तरमस्कभायदस्कभायदुत्तरगो सधस्थम् उत्तरगुं सधस्तगुं सधस्थमुत्तरमुत्तरगुं सधस्थं विचक्रमाणो विचक्रमाणः सधस्थमुत्तरमुत्तरगुं सधस्थं विचक्रमाणः सधस्थं विचक्रमाणो विचक्रमाणः सधस्थगुं सधस्थं विचक्रमाणस्त्रेधा त्रेधा विचक्रमाणः सधस्थगुं सधस्थं विचक्रमाणस्त्रेधा सधस्थमिति सधास्थम् विचक्रमाणस्त्रेधा त्रेधा विचक्रमाणो विचक्रमाणस्त्रेधोरुगाय उरुगाय स्त्रेधा विचक्रमाणो विचक्रमाणस्त्रेधोरुगायः विचक्रमाण इति विचक्रमाणः त्रेधोरुगाय उरुगाय स्त्रेधा त्रेधोरुगायो विष्णोर्विष्णोरुगाय स्त्रेधा त्रेधोरुगायो विष्णोः उरुगायो विष्णोर्विष्णोरुगाय उरुगायो विष्णोरराटगुरराटं विष्णोरुगाय उरुगायो विष्णोरराटम् उरुगाय इत्युरुगायः रराटगुरराटं विष्णोर्विष्णोरराटमस्य शिरराटं विष्णोर्विष्णोरराटमसि रराटमस्य शिरराटगुं रराटमसि विष्णोर्विष्णोरसि रराटगुं रराटमसि विष्णोः विष्णोर्विष्णोरस्य सि विष्णोः पृष्ठं पृष्ठं विष्णोरस्य सि विष्णोः पृष्ठं विष्णोः पृष्ठं पृष्ठं विष्णोर्विष्णोः पृष्ठमस्य सि पृष्ठं विष्णोः पृष्ठमसि पृष्ठमस्य सि पृष्ठं पृष्ठमसि विष्णोर्विष्णोरसि पृष्ठं पृष्ठमसि विष्णोः विष्णोर्विष्णोरस्य सि विष्णोश्न्यत्रे श्न्यत्रे विष्णोरस्य सि विष्णोश्न्यत्रे विष्णोश्न्यत्रे श्न्यत्रे विष्णोर्विष्णोश्न्यत्रे स्थस्थश्न्यत्रे विष्णोर्विष्णोश्न्यत्रे स्थस्थश्न्यत्रे श्न्यत्रे स्थो विष्णोर्विष्णोस्थश्न्यत्रे श्न्यत्रे स्थो विष्णोः विष्णोर्विष्णोस्थस्थो विष्णो स्योर्विष्णोस्थस्थो विष्णो स्योः स्योर्विष्णोर्विष्णोस्योरस्य स्योर्विष्णोर्विष्णोस्योरसि स्योरस्य स्योरसि विष्णोर्विष्णोरसि स्योरसि विष्णोः विष्णोर्विष्णोरस्य सि विष्णोर्ध्रुवं ध्रुवं विष्णोरस्य सि विष्णोर्ध्रुवं विष्णोर्ध्रुवं
ध्रुवम् ध्रुवम् विष्णोर्विष्णोर्ध्रुवमस्यसि ध्रुवम् विष्णोर्विष्णोर्ध्रुवमसि ध्रुवमस्यसि ध्रुवम् ध्रुवमसि वैष्णवम् वैष्णवमसि ध्रुवम् ध्रुवमसि वैष्णवम् वैष्णवमस्यसि वैष्णवमस्यसि वैष्णवमस्यसि